ॐ कैवल्या सर्वत्राद्याता प्रज्ञा सगुणा नमोऽस्तु ते। स्वनिष्ठवरपुरुषार्थ कर्तृत्वं भस्मीपटलं। स्वनिष्ठोनिष्ठस्वरूपस्वनिष्ठकालध्वज स्वनिष्ठ अनन्तस्य सर्वत्रं मङ्गलं कुरु। नादा स्वधर्मनडतां वाक्पावनप्रवाहे अक्षरविहारिणि सनातन सर्वमूर्ते निर्मोहिणी हितमनः वाग्दानशीले परब्रह्मदयते तव सुप्रभातम्। स्वयमैश्वर्यहृदि विहारमूर्ते जगत्कालत्रयाधिरोहणनिहन्त हृदि बुद्धेन्द्रियदृक्शूलपाने भुवनाधारदयते अन्तरनिधे। अष्टाक्षरमूलपुरुषा पञ्चाक्षरादिष्ट पीयूषतत्त्वनिर्गुणिभ्रमवारिणी अद्वैतकृतयुगखण्डत्वं निदर्शन स्वरूपदर्शनविभो तव सुप्रभातम्। पञ्चातीर्थसमाकृतधन्यपाद प्रज्ञापीठादिष्टं निवृता जगत्पति कल्पातीतानकल्पा कल्पाधारसविकल्प हृदयाद्रिसाक्षि विभो तव सुप्रभातम्। ज्वालामाला सरसिजपुष्पविकास आदित्यवर्णादिचरच्चन्द्रचाक्षाधर आग्नेयचक्रनिलया सद्गम्य ऐक्यहैः अतीतपुरपथे तव सुप्रभातम्। उद्दीप उर्वीधरक्षेत्रातीतक्षेत्रज्ञ साकारयुधिष्ठजवनो साक्षी चरवासी शिल्पि अन्तरवैकल्यनाशनः जगत्मूलविभो तव सुप्रभातम्। उल्लेखातीत भुवनाधार भुवनपालक भावतपदाधिपति जगत्पति वेदाग्रो वेदस्याक्षरमूलाधार सर्वान्तरविभो तव सुप्रभातम्। स्मितां वदने सिकितत्त्वसमानित्व डङ्कानिनाद अतीतमौनाभीष्टतत्त्व निर्गुणतत्त्वासीन आत्मोन्मेषकारक कालातीत विभो तव सुप्रभातम्। वेदाभरणमुग्धस्मितदेदीप्यमाने सहस्रशीर्षविश्वशम्भुवं महन्तं विश्वाधार विश्वभूत विश्वाक्ष तिष्ठति दिनादेश विभो तव सुप्रभातम्। उर्वी सहृदय उल्लेसाख्यायोजन मोक्षप्रियं कृतकृत्वनिवारणस्य शब्दातीतवास सर्वशब्दमूलम् आदिमध्यान्तरहितः तव सुप्रभातम्। अस्मिन्नाकाशनिवासदया सिन्धो परब्रह्म सर्वव्यापकनित्यानन्दो शुद्धमनोलयान्त सर्वव्यापे यति हृदयपुरपथे तव सुप्रभातम्। स्वस्वरूपपुष्करिणि पुनीत निर्मलांस वेदसारासनादिष्ट निर्गुणयुधिष्ठर क्रोधमोहादिभावभस्मीपटलाग्निमूर्ते जगत्पुरपथे तव सुप्रभातम्। सर्वव्यापकव्यक्ताव्यक्तव्यवस्थित बाह्यमुखत्व जीवत्व साक्षि तत्त्वं श्रिये जाततदादस्य विरूपाक्ष वीक्षते अन्तरनिवास विभो तव सुप्रभातम्। सनातन परचतुर्युग मूल पुरुष अनादिनाथ जीवनिनाथ मूल प्राणनाथ आद्यन्तरहित न भवित विज्ञान सहित पंचभूतापुरपथे तव सुप्रभातम्। सनातन प्रमाणागामि हरण गुणनाशन उदासीन जनमोचन स्वप्रकाशाय अणियान् अद्वैत सिद्धे निर्गुणपुरपथे तव सुप्रभातम्। निगूढत्वस्पर्श अरूपरूप विराट रूप सर्वभूतहित जगत्कल्याणकारक जन्म निवारक अमृतवासमृत हत योगसहित अगम्य पुरपथे तव सुप्रभातम्। ध्यानानुष्ठान प्रियनयनादेश अलोकन अक्षोभ्य सर्व अस्तित्व अंतर्गत सनातन कल्पित परिशून्य शेष चतुर्युग पुरपते तव सुप्रभातम्। जगच्चक्षुतीक्षण वीक्षण मुमुक्षु रक्षणः निष्कल्मष नित्य चान्द्री पक्ष प्रसन्नः सर्व अस्तित्वांतर्गत नियंत खगोळपुरपथे तव सुप्रभातम्। भूतातीत सर्वभूतहितदया दृष्टे प्रज्ञानग्रास अद्वैत ऐक्य प्राप्ते भूत भविष्य मोचन स्वयं अधिरोहण नमो अंबरपुरपते तव सुप्रभातं। ज्ञानगाण्डीव अनन्तस्वरूप जक्षणं कोदण्डन चेतदयार्धदृक्पाने मोक्षार्धजन हृदय सरसिज कृपाक्ष आदिमध्यान्तपुरपते तव सुप्रभातम्। अन्धत्वहतः हृदि मन्दिर सूर्यरश्मे शान्तासन ज्ञानपिनाकदारि आद्यन्तरहिते कालगमन कालारूढ कालातीत कालमूल चतुर्दश भुवन पुरपते तव सुप्रभातम्। सर्वाकृते सर्वरूप स्वरूप संभवे हृदय तल्पासन मनोरागादि शब्दातीत आत्मोन्मेष सुमङ्गन्ध स्वाधन प्रिय अमृत पुरपते तव सुप्रभातम्। ज्ञानानियन्त अनन्यसाकारनयनं गोप्यं वेदा पितामहा विश्वादाय जीवदादं दैत्याद्वैत हृदयतल्पादिष्ट समनः त्रिपुरान्तपुरपते तव सुप्रभातम्। शशिशेखर शेखर ज्ञान गङ्गाकर वर्णनातीत वर्णरहित विराग जगान्त ब्रह्मत्व अनन्त ऊर्ध्व मार्गदर्शे स्वरूप पुरपते तव सुप्रभातम्। ऋषोदय ध्यानवरान्तर चक्षु विकास कैङ्कर्यचर्य मुक्तः अन्तर्मुख दर्शनः वेदान्तवास तपो निवास जीव ब्रह्मैक्यैः अखण्ड पुरपते तव सुप्रभातम्। जगन्निवास सदाश्रयदया सिन्धो भवसागर रक्षक सूक्ष्म मार्गदर्शक उद्दीपोदेश उद्धरणोद्दीपक्षोभनाशनः स्वेच्छा पुरपते तव सुप्रभातम्। अमृतसमये पठे नित्यम् अनन्त ब्रह्मानुभवम् प्रभातसमये पठे नित्यं जननमरणविमोचनमार्गदर्शकम् सर्वकाले पठे।